ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां खानिलाग्न्यब्धरित्र्यन्तं स्रक्फणीवोद्गतं यतः ध्वान्तच्छिदे नमस्तस्मै हरये बुद्धिसाक्षिणे अलब्ध्वातिशयं यस्माद्व्यावृत्तास्तमबाधयः गरीयसे नमस्तस्मा अविद्याग्रन्थिभेदिने। नैष्कर्म्यसिद्धेः द्वितीयः अध्यायः। तत्र द्वितीयः श्लोकः। अत्र कश्चन पूर्वपक्षः उपस्थाप्यते। योऽयम् अहं ब्रह्मेति वाक्यार्थः तत्प्रतिपत्तिर्वाक्यादेवेति प्रत्यक्षादीनाम् अनेवं विषयत्वात् इत्यवादिशम्। तस्य विशुद्ध्यर्थम् अनैकान्तिकत्वं पूर्वपक्षत्वेन उपस्थाप्यते। अहं ब्रह्म इति यः वाक्यार्थः अस्य प्रतिपत्तिः वाक्यादेव भवति, वेदान्तवाक्यादेव भवति। कुतः? प्रत्यक्षादीनाम् अनेवं विषयत्वात्। प्रत्यक्षादीनां जीवब्रह्मणोरैक्यं विषयो न भवति। तस्मात् तत्र वेदान्तवाक्यमेव प्रमाणम्। तस्मात् अहं ब्रह्मास्मि इति जीवब्रह्मणोः यदैक्यविज्ञानं वर्तते तद् वेदान्तवाक्यादेव जन्यते इत्यवादिशम् इति आचार्यः पूर्वम् अवोचत्, प्रत्यपादयत्। इदानीं तस्य विशुद्ध्यर्थं स्थूणानिखननन्यायेन अस्य दार्ढ्यार्थम् एतस्य सिद्धान्तस्य दार्ढ्यार्थम् अनैकान्तिकत्वं पूर्वपक्षत्वेन उपस्थाप्यते। वाक्यम् एव ज्ञानसाधनम् इति यः सिद्धान्तो वर्तते तत्र अनैकान्तिकत्वं पूर्वपक्षिणा प्रदर्श्यते। इत्युक्ते वाक्यम् एव ज्ञानसाधनं भवेत्, ऐक्यज्ञानसाधनं भवेत् इति नियमो नास्ति। अस्य नियमस्य क्वचिद् व्यभिचारः दृश्यते इति पूर्वपक्षी ब्रूते। अत्र अनैकान्तिकत्वम् इत्युक्ते सव्यभिचारित्वम् इत्यर्थः। तत्र पञ्चहेत्वाभासाः सन्ति खलु, तत्र एकः हेत्वाभासः सव्यभिचारः इत्यस्ति। सव्यभिचारः इत्युक्ते अनैकान्तिकः।
सव्यभिचारो नैकान्तिकः। अत्र वाक्यम् एव ज्ञानसाधनम् इति नियमो नास्ति। अस्य नियमस्य व्यभिचारो दृश्यते। क्वचिद् वाक्यभिन्नेनापि साधनेन आत्मज्ञानं जन्यते। तस्माद् वाक्यमेव तत्र साधनं, वाक्यमेव ज्ञानं जनयति इति वक्तुं न शक्यते इति पूर्वपक्षी ब्रूते। तत्र श्लोकं पठामः। कृत्स्नानात्मनिवृत्तौ च कश्चिदाप्नोति निर्वृतिम् श्रुतिवाक्यस्मृतेश्चान्यः स्मार्यते च वचोपरः। अत्र वाक्यश्रवणभिन्नानि त्रीणि साधनानि प्रदर्श्यन्ते। एभ्यः त्रिभ्यः साधनेभ्यः केषाञ्चित् ज्ञानम् उदेति। वाक्यभिन्नेभ्यः अथवा वाक्यश्रवणभिन्नेभ्यः त्रिभ्यः साधनेभ्यः केषाञ्चित् ज्ञानम् उदीयमानं दृश्यते। तस्मात् वाक्यम् एव तत्र कारणम् इति न वक्तुं शक्यते इत्यभिप्रैति पूर्वपक्षी। कृत्स्नानात्मनिवृत्तौ च कश्चिदाप्नोति निर्वृतिम्। तत्र प्रथमं साधनमुच्यते। कश्चिन्मुमुक्षुः वेदान्तश्रवणादिकं न करोति, किन्तु ध्यानम् अनुतिष्ठति, समाधिमनुतिष्ठति। समाधौ किं भवति इति चेत् कृत्स्नानात्मनिवृत्तिर्भवति, चित्तवृत्तिनिरोधो भवति। चित्तवृत्तिनिरोधेन सर्वे अनात्मानः निवर्तन्ते। यदा चित्तवृत्तिर्निरुद्धा भवति तदा कोऽपि अनात्मा न दृश्यते। तदा किमभूत् इति चेत् अद्वैतम्, अद्वैतस्य अनुभवो भवति। तस्य अद्वैतानुभवादेव सः ज्ञानं प्राप्नोति। ज्ञानफलं निर्वृतिं मोक्षमपि प्राप्नोति इति एकं साधनमुच्यते। अत्र न वेदान्तः श्रुतः तेन, न गुरुसमीपं गतमपि तेन। कृत्स्नानात्मनिवृत्तौ च कश्चिदाप्नोति निर्वृतिम्। कश्चित् समाधिम् अनुष्ठाय अनात्मनिवृत्तिं सम्पाद्य ज्ञानं तत्फलं निर्वृतिं मोक्षं च आप्नोति। अत्र वाक्यं साधनं न भवति। वाक्यमेव साधनम् इत्यस्य अत्र व्यभिचारो वर्तते। अपरं साधनमुच्यते श्रुतवाक्यस्मृतेश्च अन्यः। अन्यः कश्चन मुमुक्षुः सः वाक्यश्रवणादेव मोक्षं न प्राप्नोति,
वाक्यश्रवणादेव आत्मज्ञानं न प्राप्नोति, किन्तु श्रुतवाक्यस्मृतेः पूर्वं कदाचित् स्मृतस्य वाक्यस्य स्मरणसमये सः ज्ञानं प्राप्नोति। बहुभ्यः वर्षेभ्यः पूर्वं कदाचित् तेन वाक्यं श्रुतं स्यात्, तत्त्वमसीति। क्वचित् कस्यचित् आचार्यस्य मुखात् तेन श्रुतं स्यात्, किन्तु तदानीं तस्य ज्ञानं न उदेति। यदा अग्रे कदाचित् वाक्यं स्मरति तदा ज्ञानम् उदेति। इति कृत्वा श्रुतवाक्यस्मृतेः अत्र वाक्यस्मरणं साधनं भवति, न तु वाक्यमेव वा वाक्यश्रवणमेव वा। वाक्यश्रवणं साधनं न भवति, वाक्यमपि साधनं न भवति, किन्तु वाक्यस्मरणं ज्ञानस्य साधनम् इत्यायातम्। एवं द्वितीयं साधनमुक्तं भवति। अत्रापि व्यभिचारो वर्तते। वाक्यादेव आत्मज्ञानमित्यस्य व्यभिचारः अत्रापि दृश्यते। इदानीं तृतीयं साधनं स्मार्यते च वचोपरः। अपरः वचः स्मार्यते, सकृत्श्रवणेन ज्ञानं न भवति तस्य। तस्मात् आचार्यः तादृशं कञ्चित् शिष्यं पौनःपुन्येन तत्त्वमसि तत्त्वमसीति स्मारयति। एवं तत्त्वमसीति स्मारणं ज्ञानसाधनं भवति। स्मारणद्वारा तस्य शिष्यस्य मनसि तत्त्वमसि इत्यस्य वाक्यार्थस्य काचित् भावना भवति, भावना निष्पद्यते। तया भावनया वाक्यार्थभावनया सः ज्ञानमाप्नोति इत्यभिप्रायः। आचार्येण वाक्यार्थः स्मार्यते, आचार्येण वाक्यं स्मार्यते, वाक्यद्वारा वाक्यार्थोऽपि स्मार्यते। तदा तस्य वाक्यार्थस्य भावनया पौनःपुन्येन मनसि वाक्यार्थविषयिकायाः वृत्तेः आवृत्त्या सः ज्ञानं प्राप्नोति। अत्रापि वाक्यं साधनं न भवति। वाक्यमेव साधनं चेत् सकृद्वाक्यश्रवणादेव तस्य ज्ञानं जातं स्यात्, किन्तु तथा नास्ति। स्मार्यते च वचोपरः इति तृतीयं साधनम्। एतेषु त्रिष्वपि साधनेषु व्यभिचारः दृश्यते, अनैकान्तिकत्वं दृश्यते। वाक्यमेव ज्ञानसाधनम् इत्यस्य नियमस्य इत्यस्याः व्याप्तेः अनैकान्तिकत्वं दृश्यते इत्यभिप्रायः। तत्र व्याख्यानं दृश्यते। वाक्यादेवेत्यत्र इति शब्दः प्रकारवचनः। तत्प्रतिपत्तिः तत्र मूले सम्बन्धे तत्प्रतिपत्तिर्वाक्यादेवेति
प्रत्यक्षादीनाम् अनेवं विषयत्वात् इत्यवादिशम्। अत्र इति शब्दः प्रकारवचनः इत्युक्ते तत्प्रतिपत्तिर्वाक्यादेव इति एवं प्रकारम् अवादिशम् इति। अहं ब्रह्मा न तत्र प्रकारवचनः इत्यस्य कोऽभिप्रायः इत्येतद् व्याख्यातृभिरुच्यते। अहं ब्रह्म इत्येवं प्रकारा प्रतिपत्तिरित्यर्थः। तत्र इति शब्देन किं द्योत्यते इति चेत् अहं ब्रह्म इत्येवं प्रकारा अत्र क्षम्यताम्, तत्र योऽयम् अहं ब्रह्मेति वाक्यार्थः, तत्र इति शब्दो वर्तते। अहं ब्रह्म इति अहं ब्रह्मेति वाक्यार्थः। तत्र यः इति शब्दः न तत्र न वाक्यादेव इत्येव अत्र उक्तं खलु। वाक्यादेव इत्यत्र इति शब्दः। वाक्यादेव इत्यत्र यः इति शब्दो वर्तते सः प्रकारवचनः। इति इत्यस्यार्थः प्रकारः इति। प्रकारः इत्यनेन किम् अभिप्रेतम् इति चेत् अहं ब्रह्म इत्येवं प्रकारा प्रतिपत्तिः। तत्र अहं ब्रह्मेति इत्येतद् अत्रापि अनुवर्तते। अहं ब्रह्म इति तत्प्रतिपत्तिः। इत्युक्ते अहं ब्रह्म इति एवं प्रकारा तत्प्रतिपत्तिः। अहं ब्रह्म इति ईदृशी या प्रतिपत्तिर्वर्तते, ईदृशं यज्ञानं वर्तते तदभिप्रेतम्। वाक्यव्यतिरेकेणापि प्रतिपत्तिदर्शनात् न वाक्यस्य नियतं हेतुत्वम् इति अनैकान्तिकत्वमेव दर्शयति कृत्स्नेति। वाक्यव्यतिरेकेणापि प्रतिपत्तिदर्शनात्, वाक्यं विना अपि अहं ब्रह्म इति केषाञ्चित् प्रतिपत्तिर्दृश्यते, केषाञ्चित् ज्ञानोत्पत्तिर्दृश्यते। तस्मात् वाक्यस्य नियतं हेतुत्वं नास्ति, वाक्यमेव नियतः हेतुः इति वक्तुं न शक्यते। तस्मात् अनैकान्तिकत्वम् एव। तस्मात् वाक्यमेव हेतुरित्यस्य सिद्धान्तस्य अनैकान्तिकत्वं वर्तते। तादृशम् अनैकान्तिकत्वं दर्शयति ग्रन्थकृत् दर्शयति। कृत्स्नेति मूले कृत्स्नानात्मनिवृत्तौ च कश्चिदाप्नोति निर्वृतिं श्रुतवाक्यस्मृतेश्चान्यः स्मार्यते च वचोपरः इति। तत्र व्याख्यानं कृत्स्नानात्मनिवृत्तौ इत्यस्य कोऽभिप्रायः इत्येतदुच्यते। कृत्स्नप्रपञ्चविलापने भेदकोपाधेरभावात्। यदा कृत्स्नः प्रपञ्चः विलाप्यते, कथं विलाप्यते इति चेत् समाध्यनुष्ठानद्वारा विलाप्यते, तदा भेदकोपाधेरभावात् तत्र भेदकोपाधिः नास्ति। कृत्स्ने प्रपञ्चे विलापिते सति कोऽपि भेदकोपाधिर्नास्ति। भेदकोपाधिरित्युक्ते नामरूपं, नामरूपे भेदकोपाधि भवतः। यदि किञ्चित् रूपं वर्तते, किञ्चिन्नाम वर्तते चेत् तत्र भेदः स्यात्। नामरूपाभ्यामेव भेदो दृश्यते। भेदकोपाधिः नामरूपात्मको भवति।
तस्य तादृशस्य भेदकोपाधेरभावात् एकत्वम् अंतरेणापि वाक्यं प्रतिपद्यते। अंतरेणापि वाक्यं तस्य भेदकोपाध्यभावद्वारा भेदकोपाध्यभावकाले सः एकत्वम् अनुभवति। वाक्यं विना एव एकत्वस्य अनुभवो भवति तस्य। यथा विराडात्मा यन्मदन्यन्नास्ति कस्मान्नु बिभेमि इति तत्र पूर्वपक्षी प्रमाणमपि प्रदर्शयति। बृहदारण्यकोपनिषदि इदं वाक्यं वर्तते। यथा विराडात्मा, तत्र विराडात्मा एवम् अनुभवति। यन्मदन्यन्नास्ति, मदन्यत् किंचिदपि नास्ति। सृष्टेः पूर्वावस्थायां, सृष्टेः प्रागवस्थायां विराजः ईदृशः अनुभवो वर्तते। तत्र द्वितीयं किंचिन्नास्ति, विराडेव अस्ति। तस्मात् सः ब्रूते यन्मदन्यन्नास्ति कस्मान्नु बिभेमि। यदि मदन्यत् किंचिन्नास्ति तर्हि कस्मात् बिभेमि। किंचित् भयकारणम् एव नास्ति। द्वितीयाद्वै भयं भवति खलु। तादृशं भयकारणं द्वितीयं किंचिन्नास्ति चेत् कस्मात् बिभेमि इति विराट् चिन्तयति इति। अत्र विराजः अनात्माभावे ज्ञानमुत्पन्नम् अभूत्। मदन्यत् नास्ति इत्युक्ते अनात्मा नास्ति इत्यभिप्रायः। तत्र किञ्चित् अनात्मा न दृश्यते इति। अनात्माभावेन अनात्माभावावस्थायां तस्य ज्ञानम् अभूत्। एवं यदि विराजः ज्ञानं सिद्ध्यति तर्हि अस्माकमपि तथैव सिद्ध्येत्। वाक्यश्रवणं नापेक्षते, योगानुष्ठानं क्रियताम्, तादृशम् अनुभवं समवाप्यताम्। वाक्यश्रवणं नापेक्षते इति सिद्धान्ती ब्रूते। ततः परं स्वयमेव श्रुतं वाक्यं ध्यात्वा स्मत्वा कश्चित् प्रतिपद्यते। कश्चिदन्यः आदौ वाक्यं शृणोति, आचार्यमुखाद् वाक्यं शृणोति। यदा शृणोति तदा ज्ञानं न प्राप्नोति, किन्तु वाक्यं श्रुत्वा सः एकान्तं स्थानं गत्वा तत्र श्रुतं वाक्यं स्मरति। इत्युक्ते श्रुतं वाक्यम् अधिकृत्य ध्यायति, निदिध्यासनं करोति, ध्यानं करोति। स्वयमेवं श्रुतं वाक्यं ध्यात्वा, स्मृत्वा इत्युक्ते ध्यात्वा वाक्यं ध्यायति, वाक्यार्थं ध्यायति। तदा सः प्रतिपद्यते, वाक्यार्थं प्रतिपद्यते, तदा तस्य ज्ञानमुदेति। एवं द्वितीयं साधनम्। अत्र द्वितीये साधनेपि श्रुतिप्रमाणं प्रदर्श्यते। यथा भृगुः, यथा तैत्तिरीयके भृगुः पितुर्मुखात् ब्रह्मणः लक्षणं शृणोति, वाक्यं शृणोति, किं ब्रह्म इति। यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्त्यभिसंविशन्ति इति
वाक्यस्मृतेः एवं पितुर्मुखाद् वाक्यं श्रुत्वा सः अन्यत्र गच्छति, एकान्ते गत्वा तत्र स तपोतप्यत, सः तपश्चकार। तपः इत्युक्ते ध्यानं कृतवान् इत्यभिप्रायः। एकान्ते स्थित्वा ध्यानं चकार, ततः तस्य ज्ञानम् अभूत्, उत्पन्नम् अभूत्। तदा वाक्यस्मृतेः आनन्दो ब्रह्मेति व्यजानात् इति। वाक्यस्मृतेः आनन्दो ब्रह्म इति ज्ञानम् अवाप्नोत्। इदानीं तृतीयं साधनं स्मार्यते च वचोपरः इत्यस्ति। कश्चिच्च आचार्येण वाक्यं स्मार्यते। कश्चित् स्वयमेव ध्यानं नानुतिष्ठति, स्वयमेव ध्यानम् अनुष्ठाय वाक्यं स्मृत्वा अनुभवन्न प्राप्नोति, सः आचार्येण स्मार्यते। आचार्यः पौनःपुन्येन ब्रूते तत्त्वमसि तत्त्वमसीति, तदा तस्य ज्ञानमुदेति कदाचित्। यथा श्वेतकेतुं तस्य आचार्यः तु तस्य पिता एव आसीत्। तस्य पिता नवकृत्वः तत्त्वमसि तत्त्वमसीति श्रावयति छान्दोग्ये 6 एवं नवकृत्वः तत्त्वमसीति श्रावितः स्मारितः नवमे पर्याये ज्ञानम् अवाप्तवान्। तदेवोच्यते कश्चिच्च आचार्येण वाक्यं स्मार्यते। यथा श्वेतकेतुः नवकृत्वः तत्त्वमसि तत्त्वमसीति श्वेतकेतुः स्मारितः आचार्येण। तयोरुभयोः वाक्यस्मरणमेव हेतुः न वाक्यम् इति। त्रिष्वपि पक्षेषु न वाक्यं हेतुरित्यर्थः। तयोरुभयोः इत्युक्ते द्वितीयस्य तृतीयस्य च, भृगोः श्वेतकेतोश्च वस्तुतः वाक्यस्मरणमेव हेतुः। तत्र स्मरणप्रकारे भेदो वर्तते। कश्चित् स्वयमेव स्मृतवान्, कश्चित् स्मारितः, एवं भेदो वर्तते। अन्यथा उभयोरपि हेतुः वाक्यस्मरणमेव, तत्र भेदो नास्ति इति कृत्वा वस्तुतः प्रकारद्वयमेवोक्तम् इति वक्तुं शक्यते। यद्यपि मुखतः 3 प्रकाराः उक्ताः, तथापि द्वितीयः तृतीयश्च प्रकारः, द्वितीय-तृतीयप्रकारयोः वस्तुतः भेदो नास्ति। स्मरणमेव तत्र साधनमभूत्। तयोरुभयोः वाक्यस्मरणमेव हेतुः न वाक्यम् इति त्रिष्वपि पक्षेषु, येषु त्रिष्वपि पक्षेषु न वाक्यं हेतुः। एतेषु त्रिषु अपि वाक्यं हेतुर्न भवति। विराजः, भृगोः, श्वेतकेतोश्च वाक्यं हेतुर्न अभूत्। तस्मात् तत्र व्यभिचारो वर्तते इत्याशयः। अग्रिमः श्लोकः। अग्रिमः श्लोकोऽपि पूर्वपक्षः एव। ततः परं चतुर्थः श्लोकः सिद्धान्तः।
एतत्प्रसङ्गेन तृतीयस्य श्लोकस्य सम्बन्धः मूले एतत्प्रसङ्गेन श्रोत्रन्तरोपन्यासम् उभयत्रापि संभावनाय आह। एतत्प्रसङ्गेन इत्युक्ते वाक्यं विनापि ब्रह्मात्मता प्रतिपत्ति उपन्यास प्रसंगेन श्रोत्रन्तरोपन्यासम् आह। ग्रंथकृत श्रोत्रन्तरोपन्यासमाह। श्रोत्रन्तरम् इत्युक्ते यस्य वाक्यादेव ज्ञानमुदेति सः श्रोत्रन्तरम्। अन्यः श्रोता पूर्वोक्तानां त्रयाणां श्रोतॄणां वाक्यं विनैव ज्ञानमभूत्, किन्तु अस्य श्रोतुः अस्य साधकस्य वाक्यादेव ज्ञानमुदेति। इत्युक्ते पूर्वपक्षी ब्रूते वाक्यादपि ज्ञानमुदेति इति। कस्यचिद् वाक्यात् ज्ञानमुदीयमानं दृश्यते, किन्तु कस्यचिद् अन्यस्य वाक्यं विनापि ज्ञानं सम्भवति इति पूर्वपक्षिणः अभिप्रायः। वाक्याज्ञानं नोदेतीति तेन नोच्यते, वाक्यादप्युदेति कस्यचित्, किन्तु कस्यचिद् वाक्यं विनाप्युदीयात् इत्यभिप्रायः। श्रोत्रन्तरोपन्यासम् आह। कुतः श्रोत्रन्तरोपन्यासः इति चेत् उभयत्रापि संभावनाय। उभयत्रापि इत्युक्ते वाक्यादपि वाक्यं विनापि इति उभयत्र ज्ञानप्राप्तिः भवितुमर्हति इत्येतत् संभावनाय। उभयत्रापि संभावनाय इत्युक्ते तत्र वाक्याद्वा अन्यतो वा ज्ञानोत्पत्तिः इति नियमाभाव प्रदर्शनाय। आहा। श्लोकं पठामः। वाक्यश्रवणमात्राच्च पिशाचकवदाप्नुयात् त्रिषु यादृच्छिकी सिद्धिः स्मार्यमाणे तु निश्चिता। इदानीम् अयं चतुर्थः पक्षः। चतुर्थे पक्षे वाक्यश्रवणमात्रात्, केवलेन वाक्यश्रवणेन कस्यचित् ज्ञानं भवति। सकृदेव वाक्यं श्रुत्वा कश्चित् ज्ञानं प्राप्नोति। वाक्यश्रवणमात्रा च पिशाचकवत्। तत्र दृष्टान्तः पिशाचकः इति कश्चन आसीत्। पिशाचकः कदाचित् अरण्यं गच्छति। अरण्यं गतः तत्र कस्यचिद् अधीयानस्य मुखात् तत्त्वमसि इति वाक्यं शृणोति। वस्तुतः सः एनं न उपदिशति। सः स्वयमेव अधीयानो वर्तते, अध्ययनं कुर्वन्नस्ति। तत्त्वमसि इति छान्दोग्योपनिषत् पठन्नासीत् प्रायः। तदा मार्गे
गच्छता अनेन तद्वाक्यं श्रुतम् एवं वाक्यश्रवणादेव तस्य ज्ञानं जातं तदैव सः मुक्तोऽप्यभवत्। वाक्यश्रवणमात्राच्च पिशाचकवत् अवाप्नुयात्। कश्चित् पिशाचकवत् वाक्यश्रवणमात्राच्च ज्ञानम् अवाप्नुयात् इत्युक्ते वाक्यादपि ज्ञानं भवति केषाञ्चित्, किन्तु केषाञ्चित् तथा न भवति। केषाञ्चित् वाक्यं विनापि भवितुमर्हति। अत्र त्रिषु यादृच्छिकी सिद्धिः। एवम् अत्र चत्वारि साधनान्युक्तानि। एतेषु चतुर्षु साधनेषु त्रिषु साधनेषु सिद्धिः यादृच्छिकी स्यात्। यादृच्छिकी इत्युक्ते अनियता सिद्धिः स्यात्। ज्ञानं भवत्येव इति नियमो नास्ति। कश्चिद् वाक्यं शृणोति, श्रुत्वापि ज्ञानं न प्राप्नोति। तदेवोक्तं काठके, श्रुत्वाप्येनं वेद न चैव कश्चित् इति भगवद्गीतायामस्ति। श्रुत्वाप्येनं श्रुत्वाप्येनं वेद न चैव कश्चित् इति। कश्चित् श्रुत्वापि न प्रतिपद्यते। तस्मात् वाक्यात् यादृच्छिकी सिद्धिर्भवति इत्युक्ते अनियता सिद्धिर्भवति। ज्ञानं भवति वा न वा इति न ज्ञायते, भवत्येव इति वक्तुं न शक्यते। सर्वे वेदान्तं शृण्वन्ति चेत् सर्वेषामपि ज्ञानं भवति इति निश्चयो नास्ति खलु। वेदान्तं तु अद्यतनीने काले बहवः वेदान्तं शृण्वन्ति, किन्तु बहूनां प्रायः ज्ञानं न भवति। श्रुत्वापि भूरिशः श्रुत्वापि संसारिणः एव तिष्ठन्ति। मम पुत्रः, मम पिता, मम माता, मम भगिनी एवं संसारम् अनुभवन्तः एव दृश्यन्ते। तस्मात् वाक्यश्रवणादपि यादृच्छिकी एव सिद्धिर्भवति, न तु निश्चिता सिद्धिः, न तु अनैकान्तिकी सिद्धिः। अपि च पूर्वोक्तयोः द्वयोः साधनयोः पूर्वं प्रथमं यत् साधनमुक्तं कृत्स्नानात्मनिवृत्तौ इति। कृत्स्नानात्मनिवृत्तावपि यादृच्छिकी एव सिद्धिर्भवति। प्रायः अस्माकं सर्वेषामपि असकृत् अनात्मनिवृत्तिः अनुभूयते। सुषुप्तौ तु अनुभूयते एव। ज्ञानं भवति किं? ज्ञानं तु न भवति। अनात्मनिवृत्तिः प्रत्यहम् अनुभूयते सुषुप्तौ, किन्तु ज्ञानं न भवति इति कृत्वा प्रथमे साधने अपि सिद्धिः यादृच्छिकी एव भवति, अनैकान्तिकी एव भवति। अपि च श्रुतवाक्यस्मृतेश्च यः श्रुतं वाक्यं स्वयमेव स्मरति तस्यापि ज्ञानोत्पत्तिः निश्चिता नास्ति। केषाञ्चित् भवति स्मरणेन, केषाञ्चित् स्मरणेनापि प्रायः न भवेत्। किन्तु स्मार्यमाणे तु निश्चिता। तत्र एकस्मिन्नेव साधने चतुर्षु पक्षेषु एकस्मिन्नेव पक्षे निश्चिता सिद्धिर्भवति इति पूर्वपक्षी ब्रूते।
स्मार्यमाणे तु निश्चिता यः वाक्यं स्मारितो भवति तस्य पौनःपुन्येन स्मारितस्य कदाचित् निश्चिता सिद्धिर्भवेत्। बहुकृत्वः तेन श्रूयते चेत् कदाचित् ज्ञानम् अवश्यं भवेदेव इत्यभिप्रायः। व्याख्यानं कथं तर्हि वाक्यहेतुत्वाशंका इति तत्राह यदि पूर्वोक्तेभ्यः त्रिभ्यः साधनेभ्यः ज्ञानं भवति ज्ञानमुदेति तर्हि वाक्यहेतुत्वाशंका कथं वाक्यं ज्ञानोत्पत्तौ हेतुरिति केषाञ्चिदाशंका कथं भवति केषाञ्चित् तादृशः अभिप्रायः कथं सम्भवति इति पृच्छते। इत्युक्ते पूर्वोक्तैः त्रिभिरेव साधनैः ज्ञानमुत्पद्यते चेत् वाक्यं ज्ञानसाधनम् इति पक्षः त्यज्यतां नाम। कथं कैश्चित् वाक्यम् अपि ज्ञानोत्पत्तौ हेतुर्भवति इत्युच्यते, वाक्यं ज्ञानोत्पत्तौ हेतुर्भवति इति केषाञ्चित् मतं कथं सिद्ध्यति इति शङ्कते। तत्र आह एतत्प्रसङ्गेनेति सिद्धान्ति पूर्वपक्षी ब्रूते कदाचिद् वाक्यादपि ज्ञानं भवति उदेति तस्मात् वाक्यं ज्ञानहेतुरिति मतं तिष्ठति इत्यभिप्रायः। मतं केषाञ्चिद् वर्तते इत्यभिप्रायः। एतत्प्रसङ्गेनेति मूले एतत्प्रसङ्गेन श्रोत्रन्तरोपन्यासम् उभयत्रापि सम्भावनाय आह। एतत्प्रसङ्गेन उभयत्रापि सम्भावनाय, उभयत्रापि इत्युक्ते वाक्यात् वाक्यं विनापि ज्ञानोत्पत्तिसम्भावनाय श्रोत्रन्तरोपन्यासम् आह। श्रोत्रन्तरोपन्यासम् इत्युक्ते यः वाक्यस्य श्रोता श्रुत्वा यः ज्ञानं प्राप्नोति, श्रवणमात्रेण यः ज्ञानं प्राप्नोति तम् उपन्यस्यति। व्याख्यानं वाक्यव्यतिरेकेण विराट् प्रभृतीनां त्रयाणां ज्ञानं दृष्टम्। पिशाचकस्य पुनः वाक्यश्रवणादपि तद्दृष्टम् इति उभयत्रापि ज्ञानोत्पत्तिदर्शनात् न वाक्यमेव नियमेन ज्ञानजन्महेतुः इति ज्ञापनाय इत्यर्थः। सम्बन्धग्रन्थस्य अयमभिप्रायः। उभयत्रापि सम्भावनाय इत्यस्य कोऽभिप्रायः उभयत्रापि ज्ञानोत्पत्तिदर्शनात् न वाक्यमेव नियमेन ज्ञानजन्महेतुः इति ज्ञापनाय इत्यर्थः। पिशाचकवदिति व्याख्यानं पिशाचकनामा कश्चित्। अत्र पिशाचकः इत्युक्ते वस्तुतः पिशाचः इति न मन्तव्यम्। पिशाचकनामा कश्चिदासीत्, पिशाचकः इति तस्य नाम। इदानीं प्रायः तादृशं नाम न दृश्यते। पिशाचकनामा कश्चित् अरण्यं गतः। सः अरण्यं गतः तत्र अधीयानानां तत्त्वमस्यादिवाक्यम् आकर्ण्य तस्य केचन ब्राह्मणाः अधीयानाः आसन्।
अध्ययनं कुर्वाणाः आसन्। प्रायः छान्दोग्योपनिषद् अधीयानाः आसन्। तत्र तत्त्वमसि श्वेतकेतो इति तेषाम् अध्ययनं श्रुत्वा तैः अधीयानैः उच्चार्यमाणं वाक्यं श्रुत्वा सः तत्त्वमस्यादिवाक्यम् आकर्ण्य इत्युक्ते श्रुत्वा जन्मान्तरसंस्कारबलात् सकृश्रवणमात्रेण कथं ज्ञानमाप्तवान् इति चेत् जन्मान्तरसंस्कारबलात् पूर्वमेव अस्य चित्तशुद्धिर्जाता वर्तते। यदि चित्तशुद्धिर्नास्ति चेत् श्रवणमात्रेण ज्ञानं न भवेत्। जन्मान्तरसंस्कारबलात् तदैव वाक्यार्थं प्रतिपेदे, तदैव श्रवणकाले एव अविलम्बेन आनन्तर्येण वाक्यार्थं प्रतिपेदे इति लोके प्रसिद्धमित्यर्थः। एतद् लोकप्रसिद्धं वर्तते। वस्तुतः पूर्वं यदुक्तं पूर्वेषु त्रिषु ये दृष्टान्ताः प्रदर्शिताः ते तु वैदिकाः दृष्टान्ताः, श्रौताः दृष्टान्ताः आसन्। किन्तु पिशाचकस्य कथा श्रुतौ नास्ति, लोकप्रसिद्धा वर्तते। लोके प्रसिद्धम् इत्यर्थः। अयं पुनरत्र विशेष इत्याह। यदि एभ्यश्चतुर्भ्यः अपि साधनेभ्यः ज्ञानं भवति तर्हि एषु कः विशेषो वर्तते? चतुर्षु किञ्चिदेकं साधनं स्वीक्रियताम्। सर्वेषां साधनानां फलजनने समानत्वं वर्तते वा? समानतया फलजनकत्वं वर्तते वा? अथवा कस्यचित् साधनस्य विशेषो वर्तते वा इति पृच्छते चेत् पूर्वपक्षी ब्रूते एषु चतुर्षु एकं साधनम् अनैकान्तिकं वर्तते। इत्युक्ते तस्य एकस्य साधनस्य अनुष्ठानेन निश्चितं ज्ञानम् उदीयात्, ज्ञानोत्पत्तिर्निश्चिता स्यात्। अन्येषु साधनेषु ज्ञानोत्पत्तिर्निश्चिता नास्ति। केषाञ्चित् भवेत्, केषाञ्चित् न भवेत्। तस्मात् अयमेव विशेषः। त्रिषु यादृच्छिकी सिद्धिः स्मार्यमाणे तु निश्चिता इति। स्मार्यमाणे तु निश्चिता। तस्मात् वाक्यार्थस्मारणम् एव येषु चतुर्षु साधनेषु उत्कृष्टं साधनं भवति इति पूर्वपक्षिणः अभिप्रायः। अन्येभ्यः त्रिभ्यः साधनेभ्यः वाक्यार्थस्मारणरूपं साधनं ज्यायो भवति, श्रेयो भवति। एवं पूर्वपक्षः उपस्थापितः। अस्य उत्तरम् अग्रे दीयते। तत् अग्रिमे अवसरे द्रक्ष्यामः। इदानीं स्थापयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।